सोमाय च रुद्राय रुद्राय च नमः नमस्ताम्राय ताम्राय च अरुणाय अरुणाय च नमः नमः शङ्गाय शङ्गाय च पशुपतये पशुपतये च पशुपतय इति पशुपतये च नमः नम उग्राय उग्राय च भीमाय भीमाय च नमः नमो अग्रे वधाय अग्रे वधाय च अग्रे वधायेत्यग्रे वधाय च दूरे वधाय दूरे वधाय च दूरे वधायेति दूरे वधाय च नमः नमो हन्त्रे हन्त्रे च हनीयसे हनीयसे च नमः नमो वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यो नमः हरिकेशेभ्य इति हरिकेशेभ्यः नमस्ताराय ताराय नमः नमः शम्भवे शम्भवे च शम्भव इति शम्भवे च मयो भवे मयो भवे च मयो भव इति मयः भवे च नमः नमः शङ्कराय शङ्कराय च शङ्करायेति शङ्कराय च मयस्कराय मयस्कराय च मयस्करायेति मयः कराय च नमः नमः शिवाय शिवाय च शिवतराय शिवतराय च शिवतरायेति शिवतराय च नमः नमस्तीर्थ्याय तीर्थ्याय च